ॐ गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुः साक्षात् परब्रह्म तस्मै श्री गुरवे नमः। हरिः ॐ। अग्नेः तनूः असि विष्णवे त्वा सोमस्य अतिथेः आदित्यं शेनाय सोमभृत इति सोमभृते अग्नये रायस्पोखल इति रायस्पोखले अग्नेः जनित्रम् असि बृहणौ स्थः उर्वशी आयुः पुरुरवाः मन्थामि भवतं मनः समनसाविति समनसौ सचेतसाविति सचेतसौ अरेपसौ माजज्ञम् हिग्गोदिष्टम् माजज्ञपतिमिति यज्ञपतिम् जातवेदसाविति जातवेदसौ शिवौ भवतम् अद्य नः अग्नौ अग्निः चरति प्रविष्ट इति प्रविष्टः रेखीनाम् पुत्रः अभिषुष्टिभावेत्यभिषुष्टिभाव सह नः सूनः सूयजेति सूजज जज इह देवेभ्यः हव्यम् सदम् अप्रयुच्छन्नित्यप्रयुच्छन् स्वाहा आपतय इत्यापतयित्वा परिपतय इति परिपतये गृह्णामि तनूनत्र इति तनूनत्रे शाक्वराय शक्वने ओदिष्ठाय अनादिष्टम् असि अनादिक्षम् देवानाम् ओजः अनभिषष्टित्यनभिषष्टि अभिषष्टिपा इत्यभिषष्टिपाः अनभिषष्टिन्यमित्यनभिषष्टिन्यम् अञ्जसा सत्यम् उपगेखम् स्वित इति सु इति माथाः अग्ने व्रतपा इति व्रतपाः द्वे इति द्वे व्रतपा इति व्रतपाः जातव तनुः इयम् सामयि जो इति यो मम तनुः एका सात्वयि सह नौ व्रतपत इति व्रतपदे व्रतानि तनु मे दीक्षाम् दीक्षापतिरिति दीक्षापतिः मन्यताम् अनुतपः तपस्पतिः तपः पतिरिति तपः पतिः अग्गोषुरग्गोषुरित्यग्गोषुः अग्गोषुः ते देव सोम आप्यायताम् इन्द्राय एकधनविद इत्येकधनविदे आभ्यम् इन्द्रः प्यायताम् आत्वम् इन्द्राय प्यायस्व आप्यायय अस्मान् सखिन् सन्या मेधया स्वस्ति ते देव सोम सत्यम् अशीय एष्टा इत्याष्टाः रायः प्र इके भगाय ऋतम् ऋतवादिभ्यः नमः द्यावापृथिवीभ्यम् जाते अग्ने अयः शयेत्ययः शय तनुः परिवृता गह्वरेष्ठ गह्वरेष्ठेति गह्वरेष्ठ उग्रम् पचः अप अवधीत क्रेघम् पचः अप अवधीत स्वाहा रजः शयेति रजः शजा हरिशयेति हरिशया तप्तायनीति तप्तायनि मे असि वित्तायनीति वित्तायनि मे असि अवतात मानाथितात अवतात माभ्यथितात विजेत अग्निः नभः नाम अग्ने अंगिरः आयुना नाम्ना आइः जः अस्याम् पृथिव्याम् असि जगते धना
वीतये सिको हि असि सपत्नसाहि सपत्नसहीति सपत्नसहि देवेभ्यः कल्पस्व शुन्धस्व शुम्भस्व इन्द्रघोष इति इन्द्रघोषः त्वां वसुभिरिति वसुभिः पुरस्तात् पादु प्रचेता इति प्रचेताः रुद्रैः पश्चात् मनोजवा इति मनः जवाः पितृभिरिति पितृभिः दक्षिणतः विश्वकर्मेति विश्वकर्मा आदित्यैः उत्तरतः इदम् अहं रक्तं भाः बहिर्धेति बहिर्धा जज्ञातनिः सृजामि सिग्गुहि असि स्वाहा आदित्यवनिरित्यादित्यवनिः ब्रह्मवनिरिति ब्रह्मवनिः क्षत्रवनिरिति क्षत्रवनिः सुप्रजावनिरिति सुप्रजावनिः राजपोखवनिरिति राजपोखवनिः आभः देवान् यजमानाय स्वाहा भूतेभ्यः त्वा ध्रुवः असि पृथिवीं ऋकुः ध्रुवक्षिदिति ध्रुवक्षित अन्तरिक्षम् अच्युतक्षिदित्यच्युतक्षित दिवम् अग्नेः पुरीकम् असि युञ्जते मनः उत युञ्जते धियः विप्राः विप्रस्य बृहतः विपश्चित इति विपहाचितः विहोत्राः दधे वयुनावित वयुनविदिति वयुनावित एकः इतमहि देवस्य सवितुः परिस्तुतिः परिस्तुतिरिति परिस्तुतिः स्वाहा इदम् विष्णुः द्विचक्रमे त्रेधानि दधे पदम् समूढमिति सम्मूढम् अस्य पाकुसुरे स्वाहा इरावती इति इरावती धेनुमती इति धेनुमती हि भूतम् सूयवसिनि सूयवसिनि इति सूयवसिनि मनवे दशस्याभि अस्कमनाः रोदसी इति रोदसी विष्णु इति विष्णु एते इत्येते दादर्थ पृथिवीम् अभितः मयूखैः स्वाहा देवश्रुताविति देवश्रुतौ देवेषु आभोखतम् प्राची इति प्राची प्रइतम् अध्वरम् कल्पयन्ति इति कल्पयन्ति ऊर्ध्वम् यज्ञम् नयतम् आदिभरतम् स्वम् गोष्ठम् गोष्ठमिति गोष्ठम् आपदतम् देवी इति देवी दुर्जे इति दुर्जे आयुः मानिः बालिटम् प्रजामिति प्रजाम् मानिः बालिटम् अत्र रमेधम् ब्रह्मन् पृथिव्याः विष्णोः नूकम् वीर्याणि प्रभोजम् जहा पार्थिवानि भीमम इति भीममे रजागुषि जहा अस्कभायत उत्तरमित्युत्तरम् सदस्थमिति सदस्थम् विचक्रमान इति विचक्रमानः त्रेधा उरुगाय इत्युरुगायः विष्णवे त्वा दिवः वा विष्णु इति विष्णु उत वा पृथिव्याः महः वा विष्णु इति विष्णु गुरोः अन्तरिक्षात् उभाहि हस्ता वसुना प्रणस्व आप्रजच्छ दक्षिणात् नाकुत सभ्यात् विष्णवे त्वा प्रतत विष्णुः स्तवते वीर्येण मृगः न भीमः कुचरः गिरिष्ठाः गिरिथा इति गिरिस्थाः रस्य उरुखु त्रिखु विक्रमणे त्विति विक्रमणे अधिक्षीयन्तीत्यधिक्षीयन्ति भुवनानि विश्वा विष्णोः ललाटम् असिष्णत्रे इति स्नत्रे स्थः स्युः ध्रुवः वैष्णवम् विष्णवे त्वा नारे असि इद
रक्षतम् अहम् रक्षतम् ग्रीवाः अपि कृन्दामि बृहन्न असि बृहद्रवा इति बृहतरवाः बृहतिम् इन्द्राय वाचम् वद रक्षोहनम् रक्षोहनमिति रक्षाहनम् बलगहनमिति बलगहनम् वैष्णवीम् इदम् अहम् तम् बलगम् उत गिरामि जम् मे नित्यः जम् अमात्यः निचखानेति नीचखान् समानः असमानः सबन्धुरिति सबन्धुः असबन्धुरित्यसबन्धुः सजात इति सजातः असजातः उत विद्याम् गिरामि स्वराडिति स्वराट असि सपत्नहेति सपत्नः सत्रराडिति सत्रराट अभिमातिरेत्यभिमातिः जनराडिति जनराट रक्षोहेति रक्षः सर्पराडिति सर्पराट अमित्रहेत्यमित्रः रक्षोहनः रक्षोहन इति रक्षाहनः महाबलगहन इति बलगहनः रक्षामि वैष्णवान् अवनयामि अवस्त्रीणामि रक्षोहनौ रक्षोहन इति रक्षाहनौ ब्रह्म बलगहनमिति बलगहनौ उपदधामि वैष्णवे इति वैष्णवी परिऊहामि वैष्णवे इति वैष्णवी वैष्णवम् असि वैष्णवाः स्थ जवः असि जवय अस्मद्रेखः जवय अरातिः दिवे त्वा अन्तरिक्षाय त्रिदिग्देशुन्धन्तम् लोकाः पितृकथनाः पितृसदना इति पितृसदनाः पितृकथनम् पितृसदनमिति पितृसदनम् असि उत गिवम् सभान अन्तरिक्षम् प्रणदृग्गोहस्व पृथिव्याम् द्युतानः त्वामारुतः मिनोतु मित्रावरुणौ ध्रुवेण ब्रह्मणा ब्रह्मवनेति ब्रह्मवने क्षत्रवनेति क्षत्रवने रायस्पोखवनेति रायस्पोखवने परिऊहामि ब्रह्मदृग्गोः क्षत्रम् आयुः प्रजामिति प्रजाम् ध्रुवा असि ध्रुवः अयम् यजमानः अस्मिन् आयतन इत्यायतने रजयेति प्रजया पशुभिरिति पशुभिः भूयात् घृतेन द्यावा पृथिवी इति द्यावा पृथिवी पूर्जेखम् इन्द्रस्य छदिः असि विश्वजनस्येति विश्वजनस्य छाया परित्वा कृपणः गिरः इमाः भवन्तु विश्वतः वृद्धायुमिति वृद्ध आयुम् अनुवृद्धयः दृष्टाः भवन्तु दृष्टयः इन्द्रस्य सुः असि ध्रुवः ऐन्द्रम् वैश्वदेवमिति वैश्वदेवम् विभुरिति विभुः असि प्रवाहनः प्रवाहन इति प्रवाहनः वह्निः हव्यवाहन इति हव्यवाहनः श्वात्रः प्रचेता इति प्रचेताः पुषः विश्ववेदा इति विश्ववेदाः उशिककविः अंघ्रारिः बंहारिः अवस्युः ध्रुवस्पन्न शुन्धुः मार्जालीयः सम्राडिति सम्राट
अध्वपत इत्यध्वपति प्रमातिरस्वस्ति मे अस्मिन् पथि देवयान इति देवजानि भूयात् मित्रस्य मा चक्षुषा ईक्षत्वम् अग्नयः सगराः सगरेण नाम्ना रौद्रेण अनिकेत पातमाग्नयः तिकृत भूपायत नमः वः अस्तु मामहिगुदित ज्योतिः अदि विश्वरूपमिति विश्वरूपम् विश्वेकम् देवानम् समिदिति सम्माहित त्वम् सोम तनूकृभ्य इति तनूकृतभ्यः वेकोभ्य इति वेकःभ्यः अन्नकृतेभ्य इत्यन्नकृतेभ्यः उरुजन्ता अदि वरुधम् स्वाहा रुकानः तुः आज्यस्य भेतु स्वाहा अग्नेनय सुपथेति सुपथा राये अस्मान्न विश्वानि देव वयुनानि विद्वान् जुयोधि अस्मत् जुहुरानम् तेनः भूष्टम् तेन उक्तिमिति नमः उक्तिम् विधेम अयम् मनः अग्निः परिवः कृणोतु अयम् मृदः पुरः एतु प्रभिन्दन्निति प्रभिन्दन् अयम् वाजन् जयतु वाजसातामिति वाजसातम् अयम् शत्रून् जयतु चन्द्रिकानः स्वाहा उरु विष्णो इति विष्णो विक्रमस्व उरुक्षयाय नः कृति घृतम् घृतयोन इति घृतयोनि पिब प्रप्रेति प्रप्र यज्ञपतिमिति यज्ञपतिम् तिर स्वाहा देव सवितः एकः ते सोमः तम् रक्षस्व मात्पादभन् एतत् त्वम् देव सोम देवः देवान् उपगाः इदम् अहम् मनुक्षन् सह रायः भोखेन स्वाहा निःपरुष्य पाशात् मुच्चे अभूत् यथा यथमिति यथा यथम् अमपुस्त अन्यन्न अगम् न अन्यन्न उपगम् अर्पाकत्वा परेभ्यः अविरम् परः अवरेभ्यः तम् त्वा दृढामहे देव वनस्पते देवयज्ञाय इति देवयज्ञाय देवाः त्वा देवयज्ञाय इति देवयज्ञाय जुघन्तम् विष्णवे त्वा धम्ममालेखेः अन्तरिक्षम् माहिगोदेः पृथिव्यासम् भव अयम् माहित्वा स्वधितिरिति स्वधितिः तेति जानः प्रनिनाय प्रनिनायेति प्रनिनाय महते सौभगाय अतः त्वम् देव वनस्पति शतवर्ष इति शतवर्षः वीरोः सहस्रवर्षा इति सहस्रवर्षाः वयम् रुहेम हरिः ओम् अग्रेणीः अग्रेणीत्यग्रेणीः अधे स्वावेश इति सुआवेशः उन्नेत्रेण विद्युत नेत्रेणम् एतस्य वृत्तात् अधित्वा स्थास्यति देवः त्वा सविता मध्वा सुविप्पलाभ्य इति सुविप्पलाभ्यः वा उखदिभ्यः ब्रह्मग्रेण अस्तिक्षः अन्तरिक्षम् मध्येन अप्राह पृथिवीम् उपरेण अधिगुहेः जातिर्हामानि उष्णधिकमध्ये यत्र गावः भूरिसिंहा इति भूरि